रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्य विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पातु गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पते पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्वहनिः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः हरिदश्वसहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मन्थनः शम्भुः स्त्वष्टा मार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरः स्तप्नो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुः सामपारगः घनवृष्टिरपामित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्राय
क्षणे महाबाहो रावणं त्वं वधिष्यसि। एवमुक्त्वा तदागत्यो जगाम च यथागतम्। एतत् श्रुत्वा महातेजः नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान्। त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतोऽभवत्। अथ रविर्वदन् निरीक्ष्य रामं मुदितमनः परमं प्रहृष्यमाणः। निश्चरपति संशयं विदित्वा सुरगणमध्ये गतो वचस्वरेति। इति श्री वाल्मीकि रामायणे अगस्त्यप्रीक्त आदित्य हृदयं स्तोत्रं सम्पूर्णम्।